सविता प्रधान। अहम केन्द्रीय संस्कृत विश्वविद्यालय श्री सदाशिव परिसरे शिक्षाशास्त्री द्वितीय वर्षे पठामि। अद्य मम चर्चायाः विषयः भवति पर्यावरणस्य अर्थ परिभाषा इत्यादयः। प्रथमतः भवति पर्यावरण किं वा पर्यावरणस्य अर्थः किं। पर्यावरण इति शब्दः द्वयोः शब्दयोः संयोगेन भवति। परि तथा आवरणम् इत्यर्थं पर्यावरणस्य तात्पर्यं भवति। परितः आवरणं मानवं परितः यत् भौतिक सामाजिक सांस्कृतिक प्राकृतिक वातावरणं च वर्तते तदेव पर्यावरणम्। आङ्ग्लभाषया एन्वायरमेण्ट् इति शब्दस्य प्रयोगः क्रियते। एन्वायरमेण्ट् इति शब्दस्य शाब्दिक अर्थः भवति एन्वायरन् इत्यस्य अर्थः भवति इन्सर्कल् वा आवरणं, तथा मेण्ट् इति शब्दस्य अर्थः भवति अल् अराउण्ड् वा सर्वतः। अतः संक्षेपणं पृथिवीं परितः आवरणम् एव पर्यावरणम्। एन्वायरमेण्ट् इति शब्दः एन्वलप् शब्दस्य पर्यायपि वर्तते। अतः निष्कर्षरूपेण वक्तुं शक्यते पर्यावरणं तद् वर्तते येन मानव प्रत्येक अप्रत्यक्षरूपेण प्रभाविताः भवन्ति, येन विना मानवस्य कल्पनाम् एव कर्तुं नैव शक्यते। एतत् परं भवति पर्यावरणस्य परिभाषा। पर्यावरणस्य परिभाषा बहवः विद्वांसः ददाति। तस्मात् मध्ये एकः भवति E.J. रोस् महोदयस्य मतानुसारं पर्यावरणम् एका बाह्यशक्तिः वर्तते यया मानवं प्रभावयति। अर्थात् आङ्ग्लो मध्ये वदति एन्वायरमेण्ट् इस् एन् एक्स्टर्नल् फोर्स् विच् इफेक्ट् द आर्गानिजम्। द्वितीयतः भवति हेन्री महोदय मतानुसारं परिवर्तनस्य प्रतिनिधिरूपाणि तत्त्वानि समूहरूपेण पर्यावरणम् इति अर्थेन प्रयुक्तानि सन्ति। एतानि मानवजीवनस्य समयानुरूपं परिवर्तनं संसाधयति, स्वरूपं च परिवर्तनम् आनयति। Environment is the sum total of influencing factors which modify life of the animals as well as get modified which the change of the life। इत्यर्थं तृतीयतः भवति A.J. टान्सेल् महोदय अनुसारं पर्यावरणं तासां सर्वासां दर्शनं योगः वर्तते यासु जीवाः विकासं करोति। एन्वायरमेण्ट् इस् द सम् टोटल् ऑफ कंडीशन एंड फैक्टर्स व्हिच एन्सर्कल द लाइफ ऑफ एन ऑर्गेनिज्म। पर्यावरणं द्विविधं भवति। प्रथमतः प्राकृतिकपर्यावरणं, द्वितीयतः मानवीयपर्यावरणं। प्राकृतिकपर्यावरणं मध्ये द्विविधः भवति। एकः भवति जैविकतत्त्वं, द्वितीयतः भवति अजैविकतत्त्वं। जैविकतत्त्वमध्ये आगच्छति जलमण्डलं, स्थलमण्डलं, वायुमण्डलम्। अजैविकतत्त्वमध्ये आगच्छति वनस्पतिजगत्, सूक्ष्मजगत्, प्राणिजगत्। इत्थं द्वितीयतः भवति मानविकपर्यावरणं। मानविकपर्यावरणस्य भेदः वर्तते आध्यात्मिकपर्यावरणं, धार्मिकपर्यावरणं, सांस्कृतिकपर्यावरणं, सामाजिकपर्यावरणं, शैक्षिकपर्यावरणं, राजनीतिकपर्यावरणम् इति अन्तिमः भवति तक्निक्। इत्थं भवति पर्यावरणशिक्षा किम्। पर्यावरणं शिक्षा भवति अस्मिन् जगति सर्वविध प्राकृतिक सौन्दर्ययुक्त वसुन्धरा विराजते। अत्र नानाविध वृक्षाः, पुष्पाणि, पर्वताः, नद्याः, जीवाः, जन्तवश्च सन्ति। प्रकृतौ एतेषु परस्परम् ऐक्यभावः स्थापितः वर्तते। पृथिव्यां नानाविधानि रत्नानि, खनिजपदार्थानि, वायुपदार्थाश्च विद्यन्ते। यैः आधुनिककाले ऊर्जानिर्माणं क्रियते। वस्तुतः प्रकृतिः एव अस्माकं जीवनस्य धरित्री, यां विना अस्माकं जीवनं कल्पनामपि नैव कर्तुं शक्यते। साम्प्रतिककाले औद्योगिककाल वा अस्मिन् औद्योगिककाले मानवाः बहूनि औद्योगिककार्याणि कुर्वन्ति। तेषां सञ्चालनाय विविधः प्रकाराणां खनिजपदार्थानाम् उपलब्धिः अपेक्षिताः भवन्ति। एतानि रत्नानि पृथिव्यां भूगर्भे एव प्राप्यते। एतानि प्राकृतिकसंसाधनानि प्रकृतौ
पर्याप्तमात्रायां विद्यते। यदि मानवाः एतेषाम् उपयोगं स्वीयम् आवश्यकतानां कृते करोति तर्हि एतानि संसाधनानि कदापि विलुप्तानि नैव भविष्यति। नमो नमः।